येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। इदानीं वयं सप्तम्यधिकरणे इति सूत्रे स्मः। तत्र वयं चर्चाम् आरब्धवन्तः। आधारो अधिकरणम् इति सूत्रम् अस्माभिः चर्चितम्। आधारो अधिकरणम् इति सूत्रस्य अनन्तरम् आधाराधिकरणम् इत्यस्य विवरणं कृतम् अस्माभिः। कर्तृकर्मद्वारा तन्निष्ठक्रियायाः आधारः कारकम् अधिकरणसंज्ञः स्यात्। तदनन्तरम् अधिकरणकारकं दर्शयितुम् अधिकरणकारकस्य अभिव्यक्तिनिमित्तं तत्र सप्तमी विभक्ति इति प्रतिपादयितुं तत्र सप्तम्यधिकरणे च इति सूत्रम् आरब्धम्। तत्र वयं दृष्टवन्तः अधिकरणे सप्तमी चकारात् सूत्रे चकारग्रहणमस्ति। चकारात् चकारग्रहणात् दूरान्तिकार्थेभ्यः इति। तत्र पुनः वयम् आधारविषये वयं ज्ञातवन्तः तत्र आधारः त्रिधा भवति इति दृष्टम्। औपश्लेषिकः आधारः, वैषयिकः आधारः, अभिव्यापकश्चेति आधारः त्रिधा भवति इति उक्तम्। तत्र पटे आस्ते स्थाल्यां पचति इति तत्र उदाहरणद्वयं तत्र औपश्लेषिक आधारस्य अस्माभिः दृष्टम्। वैषयिक आधारविषयेपि अस्माभिः चर्चा कृता। वैषयिक आधारविषये तत्र विषयतादिसम्बन्धमूलकः आधारः वैषयिकः इत्यपि अस्माभिः चर्चा कृता। एतद् भवन्तः स्मरन्ति, एतद्वयं ह्यः दृष्टवन्तः। विषयतादिसम्बन्धमूलकः आधारः वैषयिकः। अत्र संयोगः तस्यापि बहु ध्वनिः आयाति। अत्र संयोगः समवायो वा न भवति। अतः औपश्लेषिक अभिव्यापकातिरिक्तः सर्वः अपि आधारः वैषयिकः आधारः इत्यपि अस्माभिः दृष्टम्। तत्र पठने इच्छा अस्ति इति उदाहरणम्। कृपया म्यूट् कुर्वन्तु, कृपया बहु ध्वनिः आयाति। यथा पठने इच्छा अस्ति, पठनविषयिणी इच्छा इत्यर्थः। अत्र पठनं सिमरन् भवती इदानीं कोपस्थ अस्ति, भवती किञ्चित् पश्यतु। आम् एवं कृतम् आचार्य। सम्बन्धस्य विषयता न संयोगः समवायो वा इति इदं ज्ञेयं। यदा तत्र एकविषयः अपि अस्माभिः चर्चितः किमासीत्, यदा इदं ज्ञेयं पक्षिणः आकाशे डयन्ते
तद्वद् एवं किमस्ति शिष्यः गुरौ वसति इत्यादि उदाहरणानि तत्रापि वैषयिकस्यैव उदाहरणानि न हि अत्र संयोगः समवायो वा सम्बन्धः। अतः यत्र संयोग समवाय संबंधः यत्र भवति यत् संबंधः न भवतः तत्र सर्वत्रापि वैषयिकः आधारः इति निश्चेतव्यम् इति अस्माभिः तावत्पर्यन्तं चर्चा कृता। इदानीं वयम् इतः वयम् अग्रे गच्छामः। इदानीं तृतीयः आधारः अस्ति अभिव्यापकः इति। तर्हि औपश्लेषिकः वैषयिकः तदनन्तरं पुनः तृतीयः अस्ति अभिव्यापकः इति तृतीयः अस्ति। तत्र किमस्ति तृतीयः तत्र संयोग समवायमूलकः सकल अवयव व्यापित रूपः सकल अवयव व्यापित रूपः अभिव्यापकः इति अस्ति। तत्र सर्वत्र भवति तद् एकस्मिन् तत्र एकदेशव्यापकता नास्ति। यथा वयम् औपश्लेषिक आधारे तत्र दृष्टमस्ति एकदेशव्याप्तिरूपः आधारः इति। अर्थात् कटे उपविशति कटस्य एकदेशे उपविशति इति अस्ति। तत्र एकदेशव्याप्तिः अस्ति। परन्तु अभिव्यापकता इत्यत्र अभिव्यापक आधारस्य वैशिष्ट्यं नाम तत्र संयोग समवायमूलकः सकल अवयव व्यापितरूपः इति अस्ति। एकदेशत्वं न, तत्र पूर्णता भवति। तत्र पश्यतु उदाहरणाय एतत् स्पष्टम्, एतत् प्रसिद्धम् उदाहरणं तिलेषु तैलमस्ति इति प्रसिद्धम् उदाहरणं। तिलेषु तैलमस्ति, तिलेषु तैलमस्ति इत्यत्र किं भवति इत्युक्ते तत्र पश्यतु तिलेषु तैलमिति तिलस्य कस्मिंश्चित् एकदेशे तैलम् इति तु नास्ति। तिलस्य सर्वभागेषु तैलं भवति। तिलं पूर्णम् अभिव्याप्य तैलमस्ति। तिलस्य एकभागे एव भवति इति नास्ति। अत्र आधारः तिलानि। तिलानां तत्र किमस्ति सकलावयवेषु तैलं, तैलस्य सत्ता अस्ति। तिलस्य एकभागे तैलमस्ति इति नास्ति। एकतिलं सम्पूर्णं तत्र तैलम् अभिव्याप्य तिष्ठति। तेन कारणेन तत्तु किं भवति अभिव्यापकः आधारः इत्युच्यते। अभिव्यापकः आधारः सः। तर्हि अत्र एवं नियमः। तर्हि यथा तिलेषु तैलमस्ति इति तत् उदाहरणं, तस्य प्रसिद्धम् उदाहरणमस्ति एतत् तिलेषु तैलमस्ति इति। सम्बन्धस्य समवायः अत्र पश्यतु, सम्बन्धस्य समवायः इति उक्तं तत्र। अत्र तिलानां यथा तिलेषु तैलम् अत्र आधारः तिलानि, तिलानां सकलावयवेषु तैलमस्ति। सम्बन्धस्य समवायः तत्र समवायसम्बन्धः अस्ति, तत् पृथक् न भवति। अतः अयम् अभिव्यापकः आधारः। एवं सर्वस्मिन् आत्मा अस्ति इति उदाहरणं। सर्वस्मिन् आत्मा अस्ति, सर्वस्मिन् आत्मा इति यदा शरीरे आत्मा अस्ति, शरीरस्य कुत्र आत्मा अस्ति? यदा हस्ते आत्मा अस्ति वा, पादे आत्मा अस्ति वा, शिरसि आत्मा अस्ति वा, तथा नास्ति। शरीरम् अभिव्याप्य आत्मा अस्ति। अर्थात् पूर्णशरीरे आत्मा भवति न, तद् अभिव्याप्य तिष्ठति। तस्मात् सः आधारः अभिव्यापकः आधारः। तत्र एवम् अन्य उदाहरणादि अपि अस्ति। यदा दध्नि सर्पिः अस्ति इति अपरम् उदाहरणं। दध्नि सर्पिः अस्ति, दध्नि सर्पिः अस्ति इत्युक्ते तत्र दधि अस्ति, तत्र घृतमस्ति, दध्नः एकस्मिन् भागे घृतमस्ति इति नास्ति। दध्नः सर्वेषु भागेषु अभिव्याप्य दधि तत्र सर्पि अस्ति। एतत् अभिव्यापकस्य अपरम् एकम् उदाहरणम्। एवं तत्र एवम् अभिव्यापकः इति आधारः द्रष्टव्यः। एवम् आहत्य आधारः त्रिधा भवति इति एतस्य चर्चायाः सामान्यः आशयः। इदानीं
अस्माकं पुस्तकं प्रति आगच्छामः वयं तत्र इदानीं वयम् अग्रे पश्यामः इदानीं यत् कृतं तत्सर्वम् एकवारं पुनः पठामः अधिकरणे सप्तमी स्यात् चकारग्रहणात् दूरान्तिकार्थेभ्यः औपश्लेषिकः वैषयिकः अभिव्यापकश्चेति आधारः त्रिधा अत्र कटे आस्ते अनन्तरं स्थाल्यां पचति मोक्षे इच्छा अस्ति सर्वस्मिन् आत्मा मोक्षे इच्छा अस्ति वैषयिकः आधारः इच्छा पठने इच्छा अस्ति इति वयं तत्र दृष्टवन्तः वनस्य तत्र सर्वस्मिन् आत्मा अस्ति इति एतावत् उदाहरणानि तस्य औपश्लेषिक वैषयिक अभिव्यापकानाम् उदाहरणानि तत्र उक्तानि तदनन्तरम् इदानीं चकारग्रहणेन दूरान्तिकार्थेभ्यः इति विषयः अस्ति तत्रापि दूरशब्दस्य अन्तिकशब्दस्य तदर्थ तत्पर्यायशब्दानामपि तत्र सप्तमी विभक्तौ प्रयोगः भवति तत्र पश्यतु वनस्य दूरे वनस्य अन्तिके इत्यादि प्रयोगः दूरे इति अस्ति अन्तिके इति अस्ति तर्हि तत्र वनस्य दूरे ग्रामः वनस्य अन्तिके ग्रामः इत्यादि तत्र सप्तमी प्रयोगः भवति वस्तुतः एतस्मिन् विषये तत्र इतोपि पूर्वम् अस्माभिः एकं सूत्रं पठितमस्ति दूरान्तिकार्थेभ्यः द्वितीया च इति सूत्रं वयं पठितवन्तः तत्र विभक्तित्रयं कथितमस्ति द्वितीया पञ्चमी षष्ठी इति विभक्तित्रयं तस्मिन् सूत्रे दूर अन्तिकार्थशब्दानां योगे भवति इति अस्माभिः दृष्टं तर्हि तेन सह इदानीं तिसॄणां विभक्तीनां प्रयोग तत्र विधिः पूर्वम् अभवत् इदानीं चतुर्था विभक्ति अत्र सप्तमी विभक्तिरपि तर्हि आहत्य दूरान्तिकार्थानां शब्दानां प्रयोगः चतुर्षु विभक्तिषु भवति इत्यर्थः द्वितीया तदनन्तरं पञ्चमी तदनन्तरं षष्ठी तदनन्तरं सप्तमी च इति प्रयोगः भवति इति अस्माभिः ज्ञातव्यम् इत्युक्ते वनस्य दूरं वनस्य दूरात् वनस्य दूरस्य वनस्य दूरे इति प्रयोगः भवति एवम् अन्तिकः अन्तिकम् अन्तिकात् अन्तिकस्य अन्तिके इति प्रयोगः भवति तदेव अत्र उक्तमस्ति दूरान्तिकार्थेभ्यः तत्र विभक्तित्रयेण सह चतस्रः अत्र विभक्तयः तत्र विभक्तित्रयेण अत्र पश्यतु दूरमन्तिकम् इत्यर्थः प्रातिपदिकार्थमात्रे विधिरियं द्वितीया पञ्चमी तृतीया भीरि इत्यर्थः वस्तुतस्तु एतत् विवृतं तत्र तर्हि अत्र पश्यतु फलिताः इति अर्थात् सूत्रं यदा पश्यतु अत्र दूरान्तिकार्थेभ्यः इति विभक्तित्रयेण सह चतस्रः विभक्तयः आहत्य भवन्ति इति फलिताः इति एतावत्पर्यन्तं तत्र एतस्य विवरणमस्ति तदनन्तरम् इदानीं तत्र एकं वार्तिकमस्ति तस्य इन्विषयस्य कर्मणि उपसंख्यानम् इति एकं वार्तिकं तस्य इन्विषयस्य कर्मणि उपसंख्यानम् इति तत्र एवमस्ति तस्य इति तदा वस्तुतः सप्तमी विधायकं सूत्रमस्ति एतत् तत्प्रत्ययान्तशब्दः तस्य इत्युक्ते तत्प्रत्ययान्तशब्दस्य तत्रापि यदि तत्र तस्य इन् विषयः इन् प्रत्ययः अपि तस्य विषयः भवति तत्र किमस्ति तत्प्रत्ययः इन् प्रत्ययान्तः यः तत्प्रत्ययान्तः इत्यर्थः इन् प्रत्ययान्तः यः तत्प्रत्ययान्तः तद्दर्शयामि इन् प्रत्ययान्तः यः तत्प्रत्ययान्तः तस्य कर्मणि इति तत्र किं भवति कर्मणि तत्र तस्य इन् विषयस्य कर्मणि उपसंख्यानम् इति तत्र आशयः इत्युक्ते तस्य कर्मणि सप्तमी विभक्ति विधीयते कर्मार्थे सप्तमी विधीयते तस्य इन् विषयस्य इन् प्रत्ययान्तः यः तत्प्रत्ययान्तः इति अर्थात् तत्र भावक्तान्तात् भावप्रत्ययान्त तान्तशब्दः भावे तत्र उदाहरणेन तत् स्पष्टं भवति तत्र एवमस्ति अधीतं यदा तत्र उदाहरणं पश्यतु अधीति व्याकरणम् इति व्याकरणे इति एकं प्रयोगः तत्र वस्तुतः व्याकरणम् इति तत्र वस्तुतः कर्म अधीति व्याकरणे इति एकः प्रयोगः तस्य प्रयोगं वयं पश्यामः कथमस्ति इति तत्र वस्तुतः अधीतम् अनेन
इति अधीतम् अनेन इति विग्रहे तत्र इनि प्रत्ययान्तः शब्दः सः इनि प्रत्ययान्तः शब्दः तत्र अधिपूर्वक इङ् इति धातु अधिपूर्वक इङ् धातोः तत्र अधिपूर्वक इङ् धातु इङ् धातोः तत्र किं भवति इङ् धातोः भावार्थे तप्रत्ययः अधि उपसर्गपूर्वक इङ् धातु भावार्थे तत्र तप्रत्ययः भवति दर्शयामि अहं प्रक्रिया अत्र पश्यतु तत्र एवमस्ति अधि उपसर्गपूर्वक इङ् धातु इङ् धातुः इ इति अवशिष्यते तस्मात् तप्रत्ययः इदानीं पश्यतु इति तत्र तप्रत्ययान्तः भवति तत्र तप्रत्ययान्तः इत्युक्ते तस्मात् कः शब्दः भवति इति अधि उपसर्गपूर्व इङ् अध्ययने तद् नित्यम् अधिपूर्वकमेव भवति तस्मात् एव अध्ययनम् अध्येति अधीति इत्यादि रूपाणि भवन्ति तर्हि अस्मात् तप्रत्ययान्तात् किं रूपं भवति अधीत इति रूपं भवति रैट् अधीत इति भवति अयम् इष्टादिगणपठित रूपमस्ति तत्र तस्मात् अधीतम् इष्टादि यदि गणः अस्ति तत्र तस्मिन् गणे अयं शब्दः अस्ति तर्हि इष्टादिगणपठितत्वात् तत्र अधीतम् अनेन इत्यर्थे कर्तृर्थे कर्तरि तत्र इष्टादिभ्यश्च इति सूत्रेण तत्र इनि प्रत्ययः भवति इनि प्रत्ययः भवति इनि प्रत्ययः भवति चेत् तत्र तस्य इन् इति अवशिष्यते इन् इति अवशिष्यते अधीत इन् इति अवशिष्यते तस्मात् अधीतमनेन इति इन् प्रत्ययः अवशिष्यते तस्मात् अन्यप्रक्रियाः भूत्वा तत्र किं भवति अधीतिन् इति प्रातिपदिकं भवति अधीतिन् एतत् प्रातिपदिकं भवति अधीतिन् इति प्रातिपदिकं पश्यन्तु अयम् इदं प्रातिपदिकम् इन्नन्तः तथा तप्रत्ययान्तः इन्नन्त तप्रत्ययान्त प्रातिपदिकम् अस्ति इति तत्र प्रथमा एकवचने तत्र किं रूपं भवति एतस्य प्रथमा एकवचने अधीति इति रूपं भवति प्रथमा एकवचनम् अधीति अधीति इति रूपं भवति तत्र प्रथमा एकवचने अधीति इति रूपं भवति एतस्य शब्दस्य कर्म अस्ति कर्तरि अस्ति प्रत्ययः कर्तरि अस्ति तस्मात् तत्र अधीति इति कर्तृर्थे अस्ति अधीतमनेन इति अधीति इति भवति तर्हि किम् अधीतम् इति चेत् तस्य व्याकरणम् इति कर्म भवति फलाश्रयः तत्र किं भवति व्याकरणम् इति भवति पश्यतु व्याकरणशब्दः व्याकरण इति तस्य कर्म तर्हि तत्र इदानीं कर्म वस्तुतः व्याकरण इति अस्ति कर्म तस्मात् तत्र कर्मणि द्वितीया इति द्वितीया विभक्ति भवितुम् अर्हति कर्मणि द्वितीया इति द्वितीया विभक्ति अत्र भवितुम् अर्हति परन्तु इदानीं तं बाधित्वा तत्र किं भवति तं बाधित्वा अत्र अनेन वार्तिकेन किं वार्तिकमस्ति तत्र तस्य इन्विषयस्य कर्मण्युपसंख्यानम् इति वार्तिकेन अत्र कर्मणः अपवादः अत्र द्वितीय अपवादः सप्तमी भवति चेत् तत्र किं भवति व्याकरणे अधीति इति अधीति व्याकरणे इति तत्र प्रयोगः भवति एवं प्रयोगः भवति इदानीं भवतां विषयः ज्ञातः स्यात् व्याकरणमधीति व्याकरणे अधीति इति भवति व्याकरणं तत्र कर्मार्थे अत्र सप्तमी विभक्ति प्रयुक्ता अस्ति अयं विषयः इदानीं ज्ञातः इति मन्ये तर्हि पुनरेकवारं पश्यतु इन् प्रत्ययान्तस्य इन् प्रत्ययान्त तत्प्रत्ययान्त यदि इन् प्रत्ययान्तः अपि विषयः भवति तस्मात् कर्मार्थे किं भवति कर्मार्थे सप्तमी विभक्ति भवति इति तस्य सूत्रस्य आशयः
इति एतावत् एतस्मिन् विषये तस्य वार्तिकस्य विवरणमस्ति। अवशिष्टं यदस्ति भवन्तः बालमनोरमातः द्रष्टुं शक्नुवन्ति। तत्र एवमस्ति। तदनन्तरं पुनः अग्रे गच्छामः। तर्हि एतदभवत् इदानीम् अधीतम् अनेन इति विग्रहे इष्टादिभ्यश्च इति सूत्रेण कर्तरि इनिः। एतदहं कर्तरि इष्टादिभ्यश्च इति सूत्रस्य विवरणमपि कृतवान्। सूत्रार्थं तु भवन्तः कौमुदीतः द्रष्टुं शक्नुवन्ति। तत्समयानुसारं पश्यतु। इतोपि अग्रिमं वार्तिकमस्ति। तत्र साध्वसाधु प्रयोगे च इति अपरं वार्तिकम्। साधु शब्दस्य प्रयोगे असाधु शब्दस्य प्रयोगे च तत्र किं भवति? तत्रापि एवमेव अस्ति। तत्र यस्य विषये साधुतां दर्शयति तत्र साधु तथा असाधु शब्दानां प्रयोगे तत्र किं भवति इति अत्र अत्र बालमनोरमायां पश्यामः। सप्तमी वक्तव्या इति अस्ति। साधु असाधु प्रयोगे सप्तमी वक्तव्या इति। साधु इत्युक्ते हितकारी इत्यर्थः। साधु शब्दस्य हितकारी इत्यर्थः। असाधु शब्दस्य स्वाभाविकम् अहितकारी इत्यर्थः। तर्हि तत्र उभयत्रापि शेषषष्ठी अपवादः। उभयत्रापि शेषषष्ठी अपवादः। शेषषष्ठी अपवादः। तत्र एवमस्ति। तत्र तत्र एवं नियमः। साधु शब्दस्य प्रयोगे असाधु शब्दस्य च प्रयोगे तत्र किं भवति? यस्य उपरि साधु व्यवहारः भवति हितकारी भवति, यस्य उपरि अहितकारी भवति तयोः शब्दयोः तत्र सप्तमी विभक्तौ प्रयोगः इत्यर्थः। यदा यः कोऽपि वा अन्यस्य उपरि हितं करोति, यः कोऽपि वा अन्यस्य उपरि अहितं करोति, तर्हि यत्र हितं करोति, यस्य उपरि हितं करोति सः तत्र तत्र किं भवति? यस्य उपरि हितं करोति सः हितकारी भवति। तदनन्तरं यस्य उपरि अहितं करोति तस्यापि सप्तमी विभक्ति भवति इत्यर्थः। उभयत्रापि तथा उदाहरणाय पश्यतु। एकं प्रसिद्धम् उदाहरणं तत्र अस्ति। कृष्णः साधुः मातरि। कृष्णः साधुः मातरि, कृष्णः असाधुः मातुले इति उदाहरणं। तत्र पश्यतु। कृष्णस्य माता, मातुः हितकारी अस्ति। कृष्णः सर्वदा मातुः हितकारी अस्ति। तस्मात् तत्र मातुः हितकारी अस्ति इति कृत्वा तत्र मातृशब्दात् सप्तमी विभक्ति अनेन वार्तिकेन कृष्णः मातरि साधुः इति तत्र सप्तमी विभक्ति भवति। रैट्? तर्हि यत् मातुलः कंसः, कंसस्य उपरि कृष्णः अहितकारी अस्ति, असाधु अस्ति, अहितकारी अस्ति। कृष्णः कंसं मारितवान्, तर्हि अहितकारी अस्ति। तर्हि तत्र वाक्यमस्ति कृष्णः असाधुः मातुले इति। मातुलशब्दः सप्तमी विभक्ति। कारणं तत्र कृष्णः मातुलाय अहितं कृतवान्, अहितकारी अस्ति। तर्हि एवं तत्र उभयत्रापि साधु शब्दस्य प्रयोगे यस्य उपरि साधु अस्ति, हितकारी अस्ति, तस्मात् सप्तमी विभक्ति। असाधु शब्दस्य प्रयोगेपि एवमेव। यस्य उपरि असाधु अस्ति ततः अपि तत्र सप्तमी विभक्ति। तस्मात् उदाहरणद्वयं। साधु इत्यस्य उदाहरणमस्ति तत्र कृष्णः मातरि साधुः, कृष्णः मातुले असाधुः इति। तत्र साधु असाधु शब्दयोः प्रयोगस्य तत्र उदाहरणं तत्र दत्तमस्ति। एतदेव तत्र अत्र दत्तमस्ति। साधुः हितकारी, असाधुः अहितकारी इति। उभयत्रापि अयं शेषषष्ठी अपवादः। सम्बन्धसामान्ये तत्र शेषषष्ठी भवितुम् अर्हति। तस्मात् तत्र भिन्नमस्ति। तस्मात् भिन्नमस्ति। तस्य अपवादरूपेण अयम् इदम् अत्र वचनम् अत्र आगतमस्ति। तर्हि एतावदस्ति तस्मिन् विषये। तदनन्तरं पुनः अग्रे तर्हि साधु असाधु प्रयोगे च सप्तमी इति। सप्तमी इति अस्माभिः योजनीयमस्ति। साधु असाधु प्रयोगे च सप्तमी इति। तस्य विषयस्य कर्मणि सप्तम्याः उपसंख्यानं, तदनन्तरं पुनः साध्वसाधु प्रयोगे च सप्तमी,
निमित्तात् कर्मयोगे इति अग्रिमं वार्तिकम्। निमित्तात् कर्मयोगे इति वार्तिकमस्ति। एतत् किञ्चित् तत्र विवरणं किञ्चित् उदाहरणानि कानिचन तत्र अधिकमस्ति। निमित्तात् कर्मयोगे इति निमित्तम् इति अत्र निमित्तशब्दस्य अत्र अर्थः फलम् इति अर्थः। निमित्तम् इत्युक्ते फलम्। योगः नाम संयोगसमवायात्मकः। अत्र कर्मयोगः निमित्तमिति फलम् इति अस्ति। कर्मयोगः इति अस्ति। अर्थात् यदा कमपि निमित्तमुद्दिश्य अथवा कमपि फलमुद्दिश्य तत्र अत्र कर्म इत्यस्य अर्थः क्रिया। कर्मयोगे इत्यर्थः क्रिया। यदि कमपि निमित्तम् आधारीकृत्य कमपि फलम् आधारीकृत्य अपेक्ष्य कमपि क्रियां करोति तस्याः निमित्तं तत्र तन्निमित्तं वस्तुतः तन्निमित्तं यदि क्रियायाः कर्म भवति निमित्तवाची शब्दः तत्र यः निमित्तवाची भवति फलं भवति तत्तु तत्र कथं भवति निमित्तं निमित्तात् सप्तमी भवति। निमित्तात् सप्तमी भवति इति अर्थः। निमित्तात् सप्तमी भवति। कर्मयोगे निमित्तात् सप्तमी। काचित् क्रिया भवति क्रियया सह काचित् क्रिया भवति कमपि फलम् उद्दिश्य तत् क्रिया भवति। कमपि क्रियाम् उद्दिश्य तत्र फलमुद्दिश्य क्रिया भवति। तर्हि तत्र फलमुद्दिश्य तद्फलमुद्दिश्य या क्रिया भवति तद्फलवाचकशब्दः यद्भवति निमित्तवाचकशब्दः भवति। तस्मात् तत्र किं भवति सप्तमी विभक्ति भवति इत्यर्थः। अनन्तरं तस्य योगः तत्र निमित्तस्य योगः अपि कीदृशः भवति संयोगसमवायात्मकः। एतत् किञ्चित् टेक्निकल् अस्ति। तत्र योगः शब्दस्य अभिप्रायः संयोगः अथवा समवायसम्बन्धः भवति इति अस्ति। पश्यतु एतद् वस्तुतः किञ्चित् अहम् उदाहरणेन स्पष्टं करिष्यामि। तत्र एवमस्ति चित्राणि उदाहरणानि दत्तानि सन्ति। पश्यतु एतदेव वाक्यं चर्मणि द्वीपिनं हन्ति दन्तयोर्हन्ति कुञ्चरं केशेषु चमरीं हन्ति सीम्नि पुष्कळतो हतः इति एकम् उदाहरणम् अस्ति। तत्र पश्यतु चर्मणि द्वीपिनं हन्ति इति उदाहरणम् अस्ति। तत्र किमस्ति तत्र चर्मणि द्वीपिनं हन्ति अत्र हननक्रिया अस्ति। कं हन्ति द्वीपिनं हन्ति व्याघ्रं हन्ति। द्वीपि इत्युक्ते व्याघ्रः इत्यर्थः। व्याघ्रः इत्यर्थः। द्वीपि इति व्याघ्रः। व्याघ्रं हन्ति द्वीपिनं हन्ति। किमर्थं हन्ति तं किमर्थं मारयति तस्य चर्म स्वीकाराय। यदा व्याघ्रस्य चर्म सुन्दरं भवति तद् अलङ्कारादिकम् उपयोजकं कुर्वन्ति तर्हि तदर्थं व्याघ्रस्य हननं करोति। तर्हि अत्र एवं क्रिया अस्ति। कीदृशी क्रिया अस्ति हन्ति इति क्रिया अस्ति। तस्याः क्रियायाः फलाश्रयः अस्ति द्वीपि इत्युक्ते कर्म। राइट। तत्र निमित्तं किमस्ति चर्म फलमस्ति चर्म। राइट। इदानीं पश्यतु हन्ति इति क्रियापदं तस्य कर्म अस्ति द्वीपि क्रिया हन्ति तस्याः क्रियायाः कर्म द्वीपि तस्याः क्रियायाः फलं किमस्ति चर्म। अर्थात् विषयत्रयम् आगतं। किं किम् अस्ति एकवारं पश्यतु। अत्र एकवारं पश्यामः किञ्चित् विश्लेषणं कुर्मः। क्रियापदं किमस्ति हन्ति। क्रियापदस्य अत्र हन्ति इति क्रियापदमस्ति। तर्हि तस्य किं भवति कर्म किमस्ति द्वीपि। द्वीपि इति तस्य कर्म अस्ति। राइट। एतदपि अभवत्। तर्हि तस्य हन्ति इति क्रिया तस्य कर्म। तर्हि इदानीं प्रयोजनं किमस्ति इदानीम् एतस्य नाम एतस्य अत्र कुर्मः वयं कर्म इति द्वीपि अभवत्
रैट् एकैकं पश्यामः द्विपी अभवत् तदनन्तरम् एतस्य प्रयोजनं किं किं प्रयोजनं वा फलं वा निमित्तं वा वयं तत् पश्यामः यदा अत्र फलम् इति वयं चिन्तयामः फलम् इति अथवा निमित्तं निमित्तमिह फलम् इति पूर्वम् उक्तमस्ति निमित्तात् कर्मयोगे इत्यत्र निमित्तशब्दस्य अर्थः फलं फलं किमस्ति अत्र किमर्थम् एतत् कार्यं करोति फलमस्ति चर्म पश्यतु अत्र हन्ति इति क्रियापदं तस्य कर्म द्वीपी तस्य फलं चर्म इदानीं पश्यतु कर्म अनन्तरं फलम् एतयोः कीदृशः सम्बन्धः अत्र कर्मयोगः अस्ति कर्मणा सह एतस्य योगः कीदृशः अस्ति योगो नाम अत्र किमस्ति समवायसम्बन्धः भवति अत्र अर्थात् समवायसम्बन्धः द्वीपिनः शरीरे चर्म इति समवायसम्बन्धः अस्ति तद् यदि यदि चर्म स्वीकरोति चेत् तद् नश्यति एव तद् मरति तस्य मरणं भवति तर्हि अत्र तु समवायसम्बन्धः तदेव तत्र उक्तं योगः नाम संयोगसमवायः तत्र योगः तत्र कीदृशः अस्ति तत्र संयोगः अनन्तरं समवायः च उभयमपि अस्ति तत्र संयोगसमवायः इति सम्बन्धः इदानीं भवतः विषयज्ञानं जातं निमित्तात् कर्मयोगे इति अस्ति निमित्तात् कर्मयोगे निमित्तात् सप्तमी भवति इत्यर्थः कर्मयोगे कर्म निमित्तात् निमित्तात् इति फलात् फलवाचकशब्दात् तत् कीदृशफलवाचकशब्दात् कर्मणा युक्तं फलं योगः अपि कीदृशः योगः सम्बन्ध तत्र संयोगसमवायात्मकः सम्बन्धः भवति तर्हि पश्यतु क्रिया या कापि तस्याः कर्म तस्य फलं क्रियायाः कर्मापि भवति फलमपि भवति क्रियायाः कर्मणः अनन्तरं फलस्य च तयोः सम्बन्धः कीदृशः भवेत् तयोः सम्बन्धः संयोगसमवायात्मकः सम्बन्धः यदि भवति तत्र फलवाचकशब्दात् सप्तमी विभक्ति भवति तस्मात् अत्र किं भवति चर्मशब्दात् का विभक्ति चर्मणि इति तत्र सप्तमी विभक्ति पश्यतु अत्र कर्मद्वीपी पश्यतु इदानीं वाक्यं पूर्णं जातं चर्मणि द्वीपिनम् इति भवति चर्मणि द्वीपिनं हन्ति चर्मणि द्वीपिनं हन्ति इति चर्मणि द्वीपिनं हन्ति अर्थात् चर्मप्राप्तिनिमित्तं चर्मफलनिमित्तं चर्मनिमित्तं द्वीपिनं हन्ति इति तत्र निमित्तवाचकशब्दात् तत्र किं भवति निमित्तवाचकशब्दात् सप्तमी विभक्ति भवति इत्यर्थः विषयः ज्ञातः इति मन्ये एवमेवम् अन्य उदाहरणानि अपि द्रष्टव्यानि द्वितीयम् उदाहरणं किमस्ति तत्र चर्मणि द्वीपिनं हन्ति इत्यत्र निमित्तात् कर्मयोगे इति अर्थात् तत्र चर्म हेतुबलं तस्य तद्विहाय तु तत् स्वीकर्तुमेव न शक्नोति तस्मात् चर्मणि द्वीपिनं हन्ति पुनः द्वितीयम् उदाहरणमस्ति दन्तयोर्हन्ति कुञ्जरं दन्तयोर्हन्ति कुञ्जरं दन्तयोः कुञ्जरः नाम किमस्ति कुञ्जरः नाम हस्ति कुञ्जरः नाम गजः गजं मारयति किमर्थं गजं मारयति दन्तयोः कृते दन्तार्थं दन्तयोः कृते तत्र किं भवति दन्तार्थम् इत्यर्थः अत्र कुञ्जरेण कर्मणा तत्र दन्तयोः समवाय एव कुञ्जरस्य दन्तयोः च समवायसम्बन्धः कुञ्जरस्य दन्तयोः च समवायसम्बन्धः तद् कुञ्जरं गत्वा प्रार्थनां कर्तुं न शक्नोति भवतः दन्तौ ददातु अहं तद् विक्रयणं कृत्वा कार्यं कारयामि इति तु न भवति तस्य मारणं कृत्वा तत् स्वीकरणीयं भवति अन्यथा तु ओ भवतां एतस्य मम दन्तयोः आवश्यकता अस्ति स्वीकृत्य गच्छतु इति तु न भवति तत्तु न भवति तर्हि तदर्थं तस्य मारणं भवति तर्हि अत्रापि निमित्तं किमस्ति फलं किमस्ति दन्तौ तत्र हननक्रिया तस्य कर्म अस्ति गजः तर्हि तयोः सम्बन्धः समवायसम्बन्धः तस्मात् तत्रापि एवमेवं निमित्तशब्दः कः अस्ति तत्र निमित्तवाचकशब्दः अत्र अस्ति किं
दन्तः तस्मात् वस्तुतः किं सप्तमी भवति दन्तयोर्हन्ति कुञ्जरम् इति तत्र उदाहरणं। तृतीयम् उदाहरणमस्ति केशेषु चमरीं हन्ति। केशेषु चमरीं हन्ति। चमरी इति तत्र हरिणप्रकारः, कश्चन मृगविशेषः। तस्य किं भवति, तस्य तस्य रोमान् स्वीकृत्य तत्र भिन्न भिन्न अलङ्कारादिकं कुर्वन्ति। भवन्तः जानन्ति यदा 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 गुरुग्रन्थसाहिब् इत्यादिषु तत्र एतद् वीजनं कुर्वन्ति। पुरातनकाले राजभवनेषु राजा यदा उपविशति तस्य उपरि वीजनं करोति, तत्सर्वं तत्र किं भवति, तन्निर्माणाय तद् शुभ्रवर्णस्य निर्माणाय चमरीमृगस्य केशानाम् उपयोगं कुर्वन्ति। तर्हि तदर्थं किं कुर्वन्ति, तान् अपि मृगान् जन्तून् मारयन्ति, हन्ति चमरीं। किमर्थं तत्र किमर्थं, तत्र चमरी वस्तुतः तस्य मारणस्य आवश्यकता अस्ति वा इति अहं न जानामि। अत्र प्रयोगे अस्ति, कारणं यदा एक अजविशेषः अस्ति तस्य रोमान् स्वीकृत्य मूळ् इति तत्र निर्माणं कुर्वन्ति, तस्य मारणं न कुर्वन्ति, तत् कर्तनं कृत्वा स्वीकुर्वन्ति, तदनन्तरं पुनः अपि वर्धयति। परन्तु अत्र यथा अस्ति केशेषु चमरीं हन्ति इति अस्ति, तन्न जानामि, तत्र अस्मिन् विषये अहं न जानामि यदस्य मारणं करणीयं वा इति। एनिवे, परन्तु तत्रापि योगः अस्ति तयोः द्वयोः। अन्ततो अस्ति सीम्नि पुष्कळको हतः इति। सीम्नि पुष्कळको हतः इति तत्र तृतीयम् उदाहरणं। तत्र सीम्नि पुष्कळको हतः इति, सीमा इति अण्डकोशः। यदा यदा तत्र एकः हरिणः अस्ति, तस्य हरिणस्य तत्र अण्डकोशः भवति, तस्मात् किं प्राप्नोति, तस्मात् किं वदति, तत्र पुष्कळको हतः, अण्डकोशं करोति इति कस्तूरीमृगः अस्ति एषः इति उच्यते। कस्तूरीमृगः अस्ति, गन्धमृगः इति। पुष्कळकः नाम गन्धमृगः। गन्धमृगः इति भवन्तः जानन्ति, कस्तूरी इति सुगन्धद्रव्यमस्ति। तत् कुत्र भवति, अहमपि एतस्य वैज्ञानिकांशं न जानामि, पुस्तके यदस्ति तत् तावद् वदामि, तत्र अधिकप्रश्नः न प्रष्टव्यः, न जानामि अहं। तर्हि अत्रापि एवमेव अस्ति, तत्र सीमन् इति शब्दः अस्ति, सीमन् इति शब्दात् सप्तमी विभक्ति भवति। पुष्कळकः गन्धमृगः तदत्र दत्तमस्ति, तत्र पश्यतु, तत्र सीमा इति शब्दस्य अण्डकोशः इत्यपि अर्थः अस्ति। सीमा घट्टस्थितिक्षेत्रेषु अण्डकोशेषु च स्त्रियाम् इति मेदिनीकोशः। गन्धमृगः तत्र यदा यदा कस्तूरी इति तस्मात् तस्य मृगस्य अण्डकोशात् निष्कासयति, तद् निष्कासयति, तर्हि तदर्थं किं करोति, गन्धमृगस्य हननं करोति। तत्रापि एवमस्ति, तत्र सीमन् इति तत् सीमा अनन्तरं पुष्कळकः, एतयोः सम्बन्धः अपि समवायात्मकः सम्बन्धः। तर्हि अत्रापि एवमेवम् अस्ति, तेन अत्र सीमा अण्डकोशः, पुष्कळकः गन्धमृगः। अत्रापि तत्र एवं तत्र पुष्कळको गन्धमृगः। तर्हि सीम्नि इति तत्र सप्तमी, अत्र निमित्तं सीमा इति अस्ति, तस्मात् सीम्नि पुष्कळको हतः इति। तर्हि अत्र चर्मणि, दन्तयोः, केशेषु, सीम्नि इति एते चत्वारः शब्दाः सप्तमी विभक्तौ। किमर्थम् इत्युक्ते एते चत्वारः शब्दाः निमित्तवाचकाः इति कृत्वा तत्र सप्तमी विभक्ति भवति इति। एतत् किं भवति, यदा निमित्तात् कर्मयोगे इति तस्य वार्तिकस्य आशयः। कर्मयोगे योगविशेषः किमर्थं, तत्र समवायसंयोगात्मकः तत्र सम्बन्धः योगविशेषः इति किमर्थम् इति उक्तं। तत्र एवमस्ति, तत्र वेतनेन धान्यं लुनाति इति वाक्यम्। अत्र लुनाति इति क्रियापदं, लुनाति इति क्रियापदस्य तत्र किमस्ति, तत्र धान्यम् इति कर्म अस्ति। तत्र धान्यं लुनाति तत्रापि किमपि फलमस्ति। किं फलमस्ति, वेतनमस्ति। कश्चन कर्मकरः वेतनेन धान्यं लुनाति, कश्चन कर्मकरः वेतनेन धान्यं लुनाति इति अस्ति। तत्र कर्मकरः वेतनेन धान्यं लुनाति इत्यत्र वैशिष्ट्यं नाम किमस्ति, तत्र धान्यम् इति कर्म, वेतनम् इति फलं, परन्तु एतयोः द्वयोः मध्ये योगः नास्ति। अत्र एतयोः द्वयोः मध्ये समवायसम्बन्धः नास्ति। धान्यम् अनन्तरं वेतनं,
तस्मात् तत्र किं नास्ति, सप्तमी विभक्ति नास्ति। यदि सूत्रे वार्तिके कर्मयोगे इति यदि न भवति तर्हि तत्र किं भवति, धान्यम् इति कर्म तदनन्तरं सर्वेभ्यः निमित्तेभ्यः सप्तमी विभक्ति भवति स्म। सर्वेभ्यः निमित्तेभ्यः सर्वेभ्यः बलेभ्यः सप्तमी विभक्ति भवति स्म, परन्तु अत्र न भवति। किमर्थम्, अत्र वेतनम् इति निमित्तं धान्यम् इति कर्म एतयोः द्वयोः मध्ये किं नास्ति, एतयोः द्वयोः मध्ये समवायसम्बन्धः नास्ति। तेन कारणेन तत्र सप्तमी विभक्ति न भवति इत्यर्थः। इति वेतनेन धान्यं लुनाति इति तस्य अर्थः। तेन तत्र वेतनेन धान्यं लुनाति इति तदुदाहरणं। तेन सह अयं विषयः अत्र एतस्य विवरणम् अत्र समाप्तमस्ति। तत्र वस्तुतः एतस्य हेत्वर्थे तृतीयापि अत्र भवितुम् अर्हति। हननक्रिया, हननक्रियायाः तस्याः क्रियायाः हेतुः तत्र किमस्ति, हननक्रियायाः हेतुः तत्र अस्ति। यदा यदा चर्म भवति, दन्तः भवति, केशः भवति, हेतुः भवति, परन्तु तत्र हेतौ तृतीया अत्र प्राप्ता इति तस्य बाधा अस्ति अत्र। अर्थात् हेतुतृतीयायाः बाधा अस्ति अनेन वार्तिकेन। हेतुतृतीयायाः बाधा अर्थात् उपर्युक्त चतुर्षु उदाहरणेषु अपि हेतौ इति सूत्रेण तृतीया विभक्ति प्राप्ता, तस्य किं भवति, निषेधः भवति, बाधा भवति अत्र। पुनः अत्र एतेन तादर्थ्ये चतुर्थी वाच्य इत्यपि भवति। तादर्थ्ये तदर्थता अस्ति खलु, हननक्रिया किमर्थं हन्ति, चर्मणि, तत्र चर्मणे हन्ति इति भवितुमर्हति। तत्र तत्र दन्ताभ्यां हन्ति इति भवितुमर्हति, कारणं तत्रापि तादर्थ्यमस्ति, तदर्थता अस्ति क्रियायाः, तदर्थं तत्कार्यं, चर्मार्थं हननं, दन्तार्थं हननम् इति अस्ति। तर्हि तादर्थे चतुर्थी वाच्या इति वार्तिकस्यापि अत्र वस्तुतः बाधा अस्ति इति उभयोरपि तत्र तृतीया चतुर्थ्योः निवारणम् अनेन वार्तिकेन भवति इति एतस्य वार्तिकस्य सारांशः, निमित्तात् कर्मयोगे इति। एतदनन्तरं वयम् अग्रे गच्छामः। अनन्तरं तत्र अस्ति अग्रिमं सूत्रमस्ति यस्य च भावेन भावलक्षणम् इति अग्रिमं सूत्रम्। यस्य च भावेन भावलक्षणम्, तत्र के शब्दाः सन्ति, यस्य च भावेन भावलक्षणम् इति पदचतुष्टयमस्ति। यस्य च भावेन भावलक्षणम् इति अस्ति। यस्य इति षष्ठी एकवचनं, तदनन्तरं भावस्य यस्य च इति अस्ति, च इति अव्ययं, भावेन इति अस्ति तृतीयान्तं, भावलक्षणम् इति प्रथमा एकवचनं। भावः नाम क्रिया इत्यर्थः। भावः नाम क्रिया, भवन्तः जानन्ति तत् सत्त्वप्रधानानि नामानि भावप्रधानमाख्यातम् इति अस्ति। तत्र निरुक्ते चत्वारि पदजातानि इति प्रतिपादयति। निरुक्ते चत्वारि पदजातानि नाम आख्यात उपसर्गनिपाताः। अत्र एकैकस्य वर्णनं तत्र किमस्ति, नामरूपं नाम सत्त्वप्रधानानि नामानि, अनन्तरम् आख्यातं नाम किमस्ति, आख्यातं नाम क्रिया, तस्य क्रिया इत्युक्ते भावप्रधानम् आख्यातं, भावप्रधानं नाम क्रियाप्रधानम् आख्यातं, भावः नाम क्रिया इत्यर्थः। अत्र भावलक्षणम् इत्युक्ते भावस्य क्रियायाः धात्वर्थस्य लक्षणम् इति भावलक्षणम् इत्यर्थः। भावस्य लक्षणं भावलक्षणम् इत्युक्ते कस्य लक्षणं, क्रियायाः अथवा धात्वर्थस्य। धात्वर्थस्य, क्रिया तु धात्वर्थः न, व्यापारः, क्रिया नाम व्यापारः, धात्वर्थः। धात्वर्थस्य लक्षणमिति भावलक्षणम् इत्यर्थः। षष्ठ्यन्तं तत्र पुनः च इति अव्ययं, तदनन्तरं भावेन इति तृतीयान्तं, भावलक्षणमिति प्रथमान्तं। सप्तम्यधिकरणे च इति सूत्रात् सप्तमी इति अनुवर्तते। सप्तम्यधिकरणे च इति सूत्रं, तस्मात् सप्तमी इति तत्र अनुवृत्तिरपि भवति।
एवं तत्र विवरणम्। तत्र किमस्ति इदानीं किञ्चित् वयं तस्मिन् विषये किञ्चित् अपरव्याख्यानेन वयं पश्यामः। अत्र पश्यतु, एतदस्ति अत्र एतस्य विवरणमस्ति, किञ्चित् वयं पश्यामः। अयं विषयः उपपदसप्तमी अस्ति। उपपदसप्तमी विषयः अस्ति एषः। कारणम् अहम् आदौ एव उक्तवान्, अत्र कारकसप्तमी अपि अस्ति, उपपदसप्तमी अपि अस्ति, कर्मप्रवचनीयसप्तमी अपि अस्ति। अत्र उपपदसप्तमी अस्ति। उदाहरणेन वयं गच्छामः। बालेषु अधीयानेषु गतः, सतिसप्तमी। बालेषु अधीयानेषु गतः इति एकम् उदाहरणं तत्र वाक्यमस्ति। एतस्य वाक्यस्य विवरणं पश्यामः। एतत् सतिसप्तमी प्रयोगः, बालेषु अधीयानेषु गतः इति अस्ति। अपरमेकम् उदाहरणमस्ति, गोषु दुह्यमानासु गतः इति अपरम् एकम् उदाहरणम्। अत्र उदाहरणद्वयं तत्र दत्तमस्ति। गोषु दुह्यमानासु गतः इति एकम् उदाहरणं, बालेषु अधीयानेषु गतः इति अपरम् उदाहरणम्। तत्र सूत्रमस्ति यस्य च भावेन भावलक्षणम् इति। यस्य, यस्य इत्युक्ते तत्र किमस्ति, यस्य इत्युक्ते यस्य क्रियया क्रियान्तरं दर्शयति दक्ष्यते ततः सप्तमी स्यात्। यस्य कस्यापि विषयस्य क्रियया, एकया क्रियया अपरस्याः क्रियायाः लक्ष्यं यदि करोति, अर्थात् यस्य क्रियया क्रियान्तरं लक्ष्यते ततः सप्तमी भवति। तत्र यदा एकज्ञाप्यक्रिया एकज्ञापकक्रिया इति क्रियाद्वयं भवति। ज्ञाप्यक्रिया अनन्तरं ज्ञापकक्रिया। एका क्रिया ज्ञाप्या भवति, अर्थात् एकक्रियाद्वारा अपरां क्रियां लक्षयति इत्यर्थः। अत्र पश्यतु, ज्ञापकक्रियाश्रयात् तत्र ज्ञापकक्रिया या भवति, ज्ञाप्यक्रिया न, ज्ञापकक्रिया या भवति, का क्रिया ज्ञापकक्रिया, का क्रिया ज्ञाप्यक्रिया इति अहं प्रतिपादयामि। परन्तु शब्दद्वयं जानन्तु, एका क्रिया अस्ति ज्ञापकक्रिया, एका क्रिया अस्ति ज्ञाप्यक्रिया इति क्रियाद्वयं तत्र अस्ति। तत्र अत्र द्वे क्रिये भवतः इति उक्तम्। अत्र द्वे क्रिये भवतः। काः क्रियाः भवन्ति? तयोः एकस्याः क्रियायाः कालः निर्ज्ञातः भवति। अर्थात् पश्यतु, अर्थात् एकस्य क्रियायाः कालः स्पष्टः अस्ति। अत्र पश्यतु, बालेषु अधीयानेषु गतः, बालकाः पठन्ति, अध्ययनकालः। एका क्रिया अध्ययनमिति, अपरा क्रिया गमनमिति। तत्र प्रश्नः एवमस्ति, एतद् वस्तुतः एकस्य प्रश्नस्य उत्तरम् इति चिन्तयतु। कदा गतः इति प्रश्नः। कः गतः, कोऽपि वा भवतु, देवदत्तः कदा गतः। तर्हि कदा गतः इति तत्र वस्तुतः अनिर्ज्ञातक्रिया, गमनम् अनिर्ज्ञातमस्ति अत्र। अर्थात् कदा गतमिति न ज्ञायते, जिज्ञासा अस्ति तत्र। परन्तु कदा गतः इति अध्ययनक्रियया तस्य ज्ञापनं करोति, ज्ञापयति अध्ययनक्रियया। इत्युक्ते किं? बालकानाम् अध्ययनकालः चलति स्म, तस्मिन् समये देवदत्तः गतः। तर्हि अध्ययनकालः निर्ज्ञातक्रिया अस्ति, तस्याः समयं वयं जानीमः, सः कालः निर्ज्ञातः। गमनं कदा इति अनिर्ज्ञातं, तत्र जिज्ञासा। तर्हि तत्र किं भवति? अनिर्ज्ञातक्रिया अस्ति सा। अर्थात् अत्र क्रिया द्वे क्रिये भवतः, तयोः एकस्याः क्रियायाः कालः निर्ज्ञातः भवति, अर्थात् ज्ञायति, सम्यक् ज्ञायति, पूर्णरूपेण जानाति। अपरस्याः क्रियायाः कालः अनिर्ज्ञातः भवति, अपरस्याः क्रियायाः कालः अनिर्ज्ञातः भवति, अर्थात् निर्धारितः नास्ति, तन्न ज्ञायते।
तर्हि अत्र किं भवति? तयोः निर्ज्ञातकालक्रिया ज्ञापिका भवति। अर्थात् ज्ञापिका क्रिया या निर्ज्ञातक्रिया भवति सा ज्ञापिका भवति। अनिर्ज्ञातकालक्रिया किं भवति? ज्ञाप्या भवति। अर्थात् तदेव ज्ञापनीयं खलु। अर्थात् कदा गतः, गमनं ज्ञापनीयं, कदा गतः इति सा अनिर्ज्ञातक्रिया। तर्हि एकक्रिया निर्ज्ञातक्रिया ज्ञापिका भवति, अनिर्ज्ञातक्रिया ज्ञाप्या भवति। ज्ञाप्य ज्ञापकसम्बन्धः तत्र एवं भवति। ज्ञातं खलु? स्पष्टम् अभवत्। अर्थात् एका क्रिया निर्ज्ञाता भवति, सा क्रिया ज्ञापिका भवति। एका क्रिया अनिर्ज्ञातक्रिया भवति, सा क्रिया ज्ञाप्या भवति। तर्हि तत्र निर्ज्ञातकालक्रियाश्रयात् सप्तमी भवति। या क्रिया निर्ज्ञातकाला भवति, निर्ज्ञातकालक्रियाश्रयात् सप्तमी भवति। निर्ज्ञातकालक्रियाश्रयः कर्ता अपि भवति, कर्म अपि भवति। अर्थात् निर्ज्ञातकालक्रियाश्रयः यः अस्ति सः तु कर्ता भी भवितुम् अर्हति, स कर्मा भी भवितुम् अर्हति। निर्ज्ञातकालक्रियायाः आश्रयः तत्र एवं नियमः नास्ति। निर्ज्ञातकालक्रियायाः आश्रयः कर्ता एव भवति इति नास्ति। निर्ज्ञातकालक्रियायाः आश्रयः कर्ता भी भवितुम् अर्हति, कर्म अपि भवितुम् अर्हति। उदाहरणेन तत् स्पष्टं भवति, वयं पश्यामः। अत्र पश्यतु, इदम् उदाहरणम् अत्र अस्ति। एतेन प्रथमम् उदाहरणं तत्र पश्यामः। बालेषु अधीयानेषु गतः इति उदाहरणम्। अत्र पश्यतु, इत्यत्र अध्ययनं गमनं चेति द्वे क्रिये। कदा गतः इति प्रश्ने उत्तरं किमस्ति? अधीयानेषु बालेषु इति उत्तरम्। अत्र अध्ययनमपि ज्ञातम्, अनन्तरं तस्य कालः अपि ज्ञातः, कारणम् अध्ययनं प्रचलति, तद्वयं जानीमः। अध्ययनं ज्ञातं, तस्य कालः अपि ज्ञातः। परन्तु तथैव तेन किं भवति? तथैव गमनमपि ज्ञातं, किन्तु तस्य कालः न ज्ञातः। गमनं ज्ञातं, गतमिति जानीमः वयं, परन्तु तस्य कालः न ज्ञायते, कदा गतम् इति न ज्ञायते। तर्हि अतः अध्ययनक्रियायाः कालः निर्ज्ञातः, गमनक्रियायाः कालः अनिर्ज्ञातः। रैट्? गमनक्रियायाः कालः निर्ज्ञातः, अध्ययनक्रियायाः कालः निर्ज्ञातः, गमनक्रियायाः कालः अनिर्ज्ञातः। अतः अनिर्ज्ञातकालगमनक्रिया ज्ञाप्या। इदानीं कदा गतम् इति अनिर्ज्ञातकालक्रिया का? गमनं, स ज्ञाप्या अस्ति। कदा गतम् इति ज्ञापनीया अस्ति। तर्हि निर्ज्ञातकाल अध्ययनक्रिया ज्ञापिका, निर्ज्ञातकाल अध्ययनक्रिया ज्ञापिका। बालेषु अधीयानेषु गतः इति। बालेषु अधीयानेषु गतः इत्यत्र बालाः निर्ज्ञातकालज्ञापकक्रियाश्रयः। निर्ज्ञातकालक्रिया का अस्ति? अध्ययनं। रैट्? निर्ज्ञातकालक्रिया अध्ययनं। के अध्ययनं कुर्वन्ति? बालाः अध्ययनं कुर्वन्ति। तर्हि कर्तारः के? बालाः। अत्र निर्ज्ञातकालक्रियाश्रयः अथवा निर्ज्ञातकालज्ञापकक्रियाश्रयः बालाः भवन्ति। अतः बालशब्दात् सप्तमी प्रथमं। बालशब्दात् प्रथमं भवति बालेषु। अपूर्वम् उक्तं तत्र कर्तरि अपि तत्र किं भवति? कर्मणि अपि सप्तमी भवति, तत्र क्रियाश्रयत्वमस्ति इति। तर्हि अत्र एवमस्ति, बालाः निर्ज्ञातकालज्ञापकक्रियाश्रयः, अतः बालशब्दात् सप्तमी। अधीयानेषु इत्यत्र तु बालेषु इत्यस्य विशेषणत्वात् सप्तमी। बालेषु अधीयानेषु इति अस्ति, तर्हि अधीयानेषु इत्यत्र विशेषणत्वात् सप्तमी। अस्मिन् वाक्ये किं भवति? अत्र अस्मिन् वाक्ये कर्तृगता ज्ञापकक्रिया। अत्र एवमस्ति, अस्मिन् वाक्ये एकक्षणम्, अस्मिन् वाक्ये कर्तृगता ज्ञापकक्रिया।
अध्ययनक्रियायाः आश्रयाः बालाः कर्तारः खलु इति अस्ति तत्र। अर्थात् तत्र एवमस्ति, तत्र पूर्वमेव उक्तं, तत्र कर्तापि भवितुमर्हति कर्मापि भवितुमर्हति। निर्ज्ञातकालक्रियायाः आश्रयः कर्तापि भवितुमर्हति कर्मापि भवति। अत्र बालाः अध्ययनं कुर्वन्ति इति निर्ज्ञातकालक्रियायाः कर्तारः बालाः इति एकम् उदाहरणं। तत्र इति एतत् स्पष्टं जातम् इति मन्ये। तत् कर्तरि उदाहरणमस्ति एतत्। अर्थात् तत्र यस्य च भावेन भावलक्षणम्, एकक्रियया अपरक्रियां बोधयति, अपरक्रियायाः कालं बोधयति इत्यर्थः। एका क्रिया तया क्रिया अपरस्याः क्रियायाः क्रियाम् अपरां क्रियां ज्ञापयति इत्यर्थः। एवम् अपरम् उदाहरणमस्ति, कर्मणि उदाहरणमस्ति एतत्। अत्र किं पश्यतु, गोषु दुह्यमानासु गतः इत्यत्रापि दोहनं गमनं चेति द्वे क्रिये। अत्रापि क्रियाद्वयमस्ति। एका क्रिया अस्ति दोहनम्, अपरा क्रिया का अस्ति, अपरा क्रिया अस्ति गमनम् इति क्रियाद्वयम्। दोहनमिति क्रिया अस्ति, गमनमिति क्रिया अस्ति। अत्रापि प्रश्नः एषः, कदा गतः कदा गतः इति प्रश्नः। तर्हि तस्य उत्तरं किमस्ति? कदा गतः इत्यस्य दुह्यमानासु गोषु, दुह्यमानासु गोषु गतः, तत्र उत्तरम्। अत्र दोहनं ज्ञातं, तस्य कालोऽपि ज्ञातः, गमनं ज्ञातं, तस्य कालः न ज्ञातः। अत्र पश्यतु, अत्र दोहनं ज्ञातं, तस्य कालः अपि ज्ञातः, गमनमपि ज्ञातं, परन्तु तस्य कालः न ज्ञातः। तर्हि किं भवति तत्र? अतः दोहनक्रियायाः कालः निर्ज्ञातः, दोहनक्रियायाः कालः निर्ज्ञातः, गमनक्रियायाः कालः अनिर्ज्ञातः। तत्र अतः अनिर्ज्ञातकालगमनक्रिया ज्ञाप्या, अतः अनिर्ज्ञातकालक्रिया ज्ञाप्या, निर्ज्ञातदोहनक्रिया ज्ञापिका। दोहनक्रिया ज्ञापिका, गमनक्रिया ज्ञाप्या, दोहनक्रियया गमनक्रिया ज्ञापयति इत्यर्थः। दोहनक्रियया गमनक्रियां ज्ञापयति इत्यर्थः। तत्र इत्यत्र तत्र एवमस्ति, गोषु दुह्यमानासु गतः इत्यत्र गावः तत्र किं भवति? निर्ज्ञातकालज्ञापकक्रियाश्रयः इति भवति तत्र। अत्र गोशब्दात् सप्तमी विभक्ति भवति। अत्र कर्म अस्ति, दुह्यमानासु इत्यत्र तु गोषु इत्यस्य विशेषणत्वात् सप्तमी विभक्ति भवति। अत्र कर्मगता अस्ति। तत्र गोदोहने, तत्र वस्तुतः गोदोहने गौः कर्म भवति, गोदोहनक्रियायां गौ कर्म भवति। गां दोग्धिपयः, गां दोग्धिपयः इति स्मरन्तु, गां दोग्धिपयः इति गौ अत्र कर्म अस्ति। दोहनक्रियायाः कर्मभूताः गावः ननु इति अस्ति तत्र। एवं तत्र यस्य च भावेन भावलक्षणम् इति तत्र इदानीम् अत्र वयं पश्यामः। तत्र पश्यतु, यस्य क्रियया क्रियान्तरं लक्ष्यते ततः सप्तमी स्यात् गोषु दुह्यमानासु गतः इति एतावत्पर्यन्तं वयम् अत्र तिष्ठामः। भवन्तः किञ्चित् एका सूचना अस्ति, अहं प्रार्थनानन्तरं शान्तिमन्त्रानन्तरं वदामि, कृपया एक्सिट् न कुर्वन्तु। शान्तिमन्त्रेण अलं कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्ति।